तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानस जन्त यत्र पूर्वे साध्या सन्ति देवा ओम सयजनेन सविराज जन्मराजपुत्रैर्वाचां वरदेतार्वेः देवानाय पितरमा विवाहसते श्रद्धामना विधा ब्रह्मण ओम कद्रुद्राय प्रचेदसे मेषुष्टमाय दव्यसे वोचैमचन्दमावृते ओम सुभगाय विद्महे काममालिन्ये धीमहि तन्नो गौरी प्रचोदयात् ओम यदा ते मारुतिर्विधस्तुभ्यमिन्द्रति जय मिले आदित्य विश्वा भुवनानि जय मिले ओम गं गणपतये नमः ओम भूर्भुवः स्वाहा श्री रिद्धि बुद्धि लक्ष्मी सहित श्री सिद्धि विनायकाय सांगाय परिवार देवताभ्यो नमः मंत्र पुष्पांजलिं समर्पयामि नमः करोमि ततो गीतं वाद्यं नृत्यं छत्रं चामरं दर्पणम् आन्दोलनं सर्वराजोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि नमः करोमि अयं मे हस्तो भगवान् अयं मे भगवत्तरः मे विश्ववेशजोऽयं शिवाभिमर्शनः अयं मातायं पितायं जीवातुरागमत इदं तव प्रसर्पाणां समान्दवे दीनानाथ जानते गुरुगणैः संसेव्यमान प्रभो हरवारिट निवारणै करिपुण त्रैलोक्यनाथ प्रभो भक्तिं मे सफलान् गुरुज्व सकलान् शान्त्वापराधान् मम देहेन वाचा मनसा कृतान् मे सांसर्गिकान् जागृत स्वप्नजातान् नमोषुप्तदौर्यान् सकलापराधान् क्षमस्व हे रम्भदजानिधे त्वाम् न जानामि विसर्जनं पूजां च न जानामि क्षम्यतां परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तेन पूजितपुनया देव परिपूर्णं तदसु मे अन्यथा शरणं नास्ति त्वमेव शरणं मम समात् कारुण्यभावेन रक्ष रक्ष परमेश्वर काले वर्षतु पर्जन्य पृथिवी सज्जशालिनी तेजो डंजो परहितो ब्राह्मणा सन्तु निर्भजाः पुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः जनाः सदना सन्तु स्वस्य प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमयेषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समन्ताः सुखिनो भवन्तु सर्वे सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु कस्य दुःखम् सर्वे जनाः सुखिनो भवन्तु गणपतये नमः ओम भूर्भुवः स्वः श्रीरुद्रवतिरक्तसहित सिद्धिविनायकाय सांगाय परिवार देवताभ्यो नमः प्रार्थनां समर्पयामि नमस्करोमि पूजाग्रयादिषु न्यूनं सम्पूर्णतां याति सद्यो जनतारता मत्कृतेन यथा ज्ञानेन यथा मृदुपद्रवीः ध्यानादिषोडशोपचारैः पूजनेन सिद्धिविनायकसाङ्गसपरिवार देवता प्रीरन्तान् नमः तत्सद्ब्रह्मार्पितमस्तु कर्मणः साङ्गदासिद्ध्यर्थम् अर्घ्यप्रदानं तथा च ब्राह्मणपूजनं च करिष्येत् रोहिणी सतचन्द्रपूजनं च करिष्ये ॐ नमो भवति जायमानोन्नाङ्गे दुर्दधामेत्यग्राम् भागं देवेभ्यो विदधात्याजन् प्रचन्द्रमास्तिरते दीर्घमायो ओम भूर्भुवः स्वः रोहिणी सहित शशिने नमः आवाहयामि समस्तोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि नमस्करोमि ओम सचित्रचित्रं चितयन्तमस्मै चित्रक्षत्रचित्रतमं योधाम् चन्द्रं रयिं पूर्वीरं बृहदं चन्द्राविर्गृणते युवस्वा चन्द्राय नमः समस्तोपचारार्थे समर्पयामि अर्घ्यप्रदानम् रोहिणी सहित चंद्राय नमः गणेशाय नमस्तुभ्यां सर्वसिद्धिप्रदायक संकष्ट हर मे देवो ग्रहाणार्घ्यं नमोऽस्तुते गणेशाय नमः इदमर्घ्यं नमः ओम कृष्णपक्षे चतुर्थ्यां तो पूजितोऽसि विबुधये क्षिप्रप्रसादितो देवो ग्रहाणार्घ्यं नमोऽस्तुते ओम तिथीनामुत्तमे देवी गणेश प्रियवल्लभे सर्वसङ्कटनाशाय चतुर्थ्यार्घ्यं नमोऽस्तुते ओम क्षीरोदार्णव सम्भूत लक्ष्मी बंधो निशाकरो ग्रहाणार्घ्यं मया दत्त रोहिणी सहित शशिनः अनेनार्घ्यप्रदानेन रोहिणी सहित शशिनि सहित सिद्धिविनायकसाङ्गसपरिवार देवता प्रीरन्तान् नमः तत्सद्ब्रह्मार्पणमस्तु नमो स्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोर्वाहवे पुरुषाय जाजुते सहस्रकोटियुगधारिणे ब्राह्मणेभ्यः गन्धाजकलाराधने स्वर्जितमस्तु सुतकलाराधने स्वर्जितम् अनेन कर्मणा भगवान् परमेश्वर प्रीयताम् ओम सोमानो स्वरणं गृहे ब्राह्मणपदे कक्षीकान्तयावजजा यो देवान्योऽमि वहवसुवेत्पुटिवर्धनः सरन्तुयसुरः मानसंसोनरदोर्गणस्य ब्रह्मणपदे सखा वीरो नरशतेमिन्द्रो ब्रह्मणपदे सोमो हिनोति मर्याम् वन्दं ब्राह्मणपदे सोमेन्द्रचमर्य दक्षिणाभावो नमो नमो भवति राजमानोत्नाकेतुर्दामेत्यग्राम् भागदेवेभ्यो विदधात्याचन्द्रमास्तिरते दीर्घमायुः स्वस्ति मन्त्रार्था सफला सन्तु कर्मणा भगवान् परमेश्वर प्रीयताम् ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय ओम षट्टे विष्णवासा कृणोमि तन्मयजुरद्वजविटावजं वर्धन्तु द्वादशोटतरोगिरोमेजुरपादद्वन्द्वि सदानः विष्णवे नमो विष्णवे नमः विष्णुस्मरणा सर्वं सम्पूर्णमस्तु श्रीकृष्णार्पणमस्तु मंगलमूर्ति
घे इकडे तर पुसून घे पटकन पुसून घे गणपतये नमः. ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वाङ्गुं सस्तनूभिर्व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हरितं वाच्मि सत्यं वाच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अव अनूचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधस्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्गमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रिद्गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने
शिवसुताय श्रीवरदमूर्तये नमः। एतद्धर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्यां न देयं यो यदि मोहाददास्यति स पापीयान् भवति सहस्रावर्तनाद् यं यं कामं धिते तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मि भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यर्थर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इति उपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वाङ्गुं सस्तनूभिर्व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। कर्पूरदीपं सुमनोहर प्रभो ददामि ते देव प्रवसीदवो पापान्धकारं त्वरितं निवारय प्रज्ञानदीपं मनसि प्रदीपज ओं गं गणपतये नमः ओं भूर्भुवस्वः श्रीरित्युज्जगतिदयितोजिद्विनायकाय सांगाय सपरिवारदेवताभ्यो नमः कर्पूरदीपं समर्पयामि वातेन सगरेण रक्षा रक्षां धारयामि जलेन शीतलीकरणं पुष्पेण देवतावन्दनाम् आत्माभिवन्दनं हस्तं प्रक्षाल्य यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे उरसा चिरसा दृष्ट्या मनसा वचसा तथा कराभ्यां जानोभ्यां प्रणामोष्ट ओम गं गणपतये नमः ओम भूर्भुवस्वाहासिद्धिबुद्धिरक्तिदयितो सिद्धिविनायकाय सांगाय सपरिवारदेवताभ्यो नमः प्रदक्षिणाः नमस्कारं च समर्पयामि ओम यज्ञेन यज्ञमजडन्त देवास्तानि धर्माणि प्रथमान्यासन्नातेहनागं महिमानः सजन्त यत्र पूर्वे साध्यासन्ति देवाः ओम सयज्जनेन सविराजजन्मनागपुत्रैर्वाचां वरदेतार्वेः देवानाय पितरमाविवासते श्रद्धामना विधा ब्रह्मणः ओम कद्रुद्राय प्रचेदसे मेषोट्टमाय दव्यसे वोचैमचन्दमवृते ओम सुभगाय विद्महे काममालिन्ये धीमहि तन्नो गौरी प्रचोदयात् ओम यदा ते मारुतिर्विरस्तुभ्यमिन्द्रति जय मिले आदित्य विश्वा भुवनानि जय मिले ओम गं गणपतये नमः ओम भूर्भुवस्वः श्रीरिद्धिबुद्धिरक्तिदयितो श्रीसिद्धिविनायकाय सांगाय सपरिवारदेवताभ्यो नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमः करोमि ततो गीतं वाद्यं नृत्यं छत्रं चामरं दर्पणम् आन्दोलनं सर्वराजोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि नमः करोमि अयं मे हस्तो भगवान् अयं मे भगवत्तरः मे विश्ववेशजोऽयं शिवाभिमर्शनः अयं मातायं पितायं जीवातुरागमत इदं तव प्रसर्पणं समान्दवे दीनानाथ जानते गुरुगणैः
संसेव्यमान प्रभो हरवारिट निवारणैकरि पुनः प्रभो भक्तिं मे सफलान् कुरज्व सकलान् शान्त्वापराधान् मम देहेन वाचा मनसा कृतान् मे सांसर्गिकान् जागृतस्वप्नजातान् नमुषुप्तदौर्यान् सकलापराधान् क्षमस्व हे रम्भदजानिधे त्वाम् न जानामि न जानामि विसर्जनं पूजां च न जानामि क्षम्यतां परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तेन पूजितपुण्यादेव परिपूर्णं तदसु मे अन्यथा शरणं नास्ति त्वमेव शरणं मम समात् कारुण्यभावेन रक्ष रक्ष परमेश्वर काले वर्षतु पर्जन्य पृथिवी सज्जदालिनी तेजो डङ्गो परहितो ब्राह्मणा सन्तु निर्भजाः पुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः जनाः सदना सन्तु जीवन्तु शरदां स्वस्य प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमयेषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समन्ताः सुखिनो भवन्तु सर्वे सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु कश्चित् सर्वे दुःखमार्गे जया सुखिनो भवन्तु गणपतये नमः ॐ भूर्भुवः स्वः जनिर्देवतिरक्तसहित सिद्धिविनायकारिताङ्गारित परिवारदेवताभ्यो नमः प्रार्थनां समर्पयामि नमस्करोमि पूजाग्रयादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतमनेन मत्कृतेन यथा ज्ञानेन यथा मृदुपजद्रवीः ध्यानादिषोडशोपचारैः पूजनेन सिद्धिविनायकसाङ्गसपरिवारदेवता प्रीरन्तान् नमः तत्सद्ब्रह्मार्पितमस्तु कर्मणः साङ्गदा सिद्ध्यर्थम् अर्घ्य अर्घ्यप्रदानं तथा च ब्राह्मणपूजनं च कर्षितात रोहिणी सतचन्द्रपूजनं च करिष्ये ॐ नमो भवति जायमानोन्नाङ्गे दुर्ददामेत्यग्राम् भागं देवेभ्यो विदधात्याजन् प्रचन्द्रमास्तिरते दीर्घमायो ॐ भूर्भुवः स्वः रोहिणी सहित शशिने नमः आवाहयामि समस्तोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि नमस्करोमि ॐ सचित्रचित्रं चितयान्तमस्मै चित्रक्षत्रचित्रतमं योधां चन्द्रं रयिं पूर्ववीरां बृहदं चन्द्राविर्गृणते युवस्वा चन्द्राय नमः समस्तोपचारादेन्दाक्षतपुष्पं समर्पयामि अर्घ्यप्रदानम् रोहिणी सहित चन्द्राय नमः गणेशाय नमस्तुभ्यां सर्वसिद्धिप्रदायक संकष्ट हर मे देवो ग्रहाणार्घ्यं नमोऽस्तुते गणेशाय नमः इदमर्घ्यं नमः ओम कृष्णपक्षे चतुर्थ्यान्तो पूजितोऽसि विबुधये क्षिप्रप्रसादितो देव ग्रहाणार्घ्यं नमोऽस्तुते ओम तिथीनामुत्तमे देवी गणेश प्रियवल्लभे सर्वसङ्कटनाशाय चतुर्थ्यार्घ्यं नमोऽस्तुते ओम क्षीरोदार्णव सम्भूत लक्ष्मी बंधो निशाकरो ग्रहाणार्घ्यं मया दत्त रोहिणी सहित शशिनार्घ्यप्रदानेन रोहिणी सहित शशिनि सहित सिद्धिविनायकसाङ्गसपरिवार देवता प्रीजन्तान् नमः तत्सद्ब्रह्मार्पणमस्तु नमो स्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोर्वाहवे नाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे ब्राह्मणेभ्यः गन्धाजकलाराधने स्वर्जितमस्तु सकलाराधने स्वर्जिताम् अनेन कर्मणा भगवान् परमेश्वर प्रियताम् ॐ सोमानो स्वरणं गृहे ब्राह्मणपदे कक्षीवान्दयावजया यो देवान्योऽमि वहवसुवेत्पुटिवर्धनः सरञ्जनक्तयसुरः मानसञ्जोनोररोर्विकणस्य ब्रह्मणपदे सखा वीरो नरशतेमिन्द्रो ब्रह्मणपदेः सोमो हिनोति मर्याम् तन्तं ब्राह्मणपदे सोमेन्द्र च मर्या दक्षिणाभात्वमो सः नवो नवो भवति केतुर्दामेत्यग्रां भागदेवेभ्यो विदधात्याचन्द्रमास्तिरते दीर्घमायो स्वस्ति मन्त्रार्था सफला सन्तु कर्मणा भगवान् परमेश्वर प्रीयताम् ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय ॐ वषट्य विष्णवासा कृणोमि तन्मेजुरध्वज विष्टावजं वर्धन्तु द्वादशोऽष्टदशो मे जुषपादस्वस्ति सदानः विष्णवे नमो विष्णवे नमो विष्णवे नमः विष्णुस्मरणा सर्वं सम्पूर्णमस्तु श्रीकृष्णार्पणमस्तु मंगलमूर्ति घे इकडे तर पुसून घे पटकन पुसून घे गणपतये नमः ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वाङ्गुं सस्तनूभिर्व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः
शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि